पञ्चमोऽध्यायः। ॐ भूः, ॐ भुवः, ॐ स्वः। हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तन्वाशन्तमया गिरिशन्ता विचाकशीः। जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे। शिवाङ्गिरित्रतां कुरु माहितोऽसीः पुरुषं जगत। शिवेन वचसा त्वा गिरिशच्छा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगो सुमना असत। अद्यवोचदधिवक्ता प्रथमो दैव्यो भिखक। महेश्च सर्वाञ्जं भयं सर्वांश्च धातु धान्यो धराचीः परासुव। असौ यस्ताम्रो अरुण उत बभ्रोः सुमङ्गलः। ये चैनघो रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वेदाद्गुहेण ईमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैतं गोपा अद्रसरान्नद्रसरान्नुदहार्जः सद्रष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो ये अस्य सत्वानो हन्तेभ्यो करान्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्म्योर्ज्याम्मा। याश्च ते हस्त इखवः पराता भगवो वप। विजन्दनुः कवर्धिनो विशल्यो बाणवाम् उत। अनेशन्नस्य जा इखव आभुरस्य निखङ्गदेः। जाते हेतिर्मीदुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। परिते धन्वनो हेतिरस्मान् व्रणक्तु विश्वतः। अथो ज इखुदिस्तवारे अस्मान्निदेहितं वा। अवतत्यधनुष्ट्वग्गुं सहस्राक्षशते खुदे। निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधायानातताय धृष्णवे। उपाभ्यामुदते नमो बाहुभ्यां तव धन्वने। मानो महन्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा। मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोकेतनये मान आयुखि मानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वरीर्हविमन्तः सदमित्वा हवामहे। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। सपिञ्जराय त्वीक्षीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमः। नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः। सूतायान्त्यै वनानां पतये नमः। नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नम उच्चैर्गोखाय क्रन्दयते पतीनां पतये नमः। नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निर्यातिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमः। नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निखङ्गिण इकुदिमते तस्कराणां पतये नमो नमः। सृकायिभ्यो जिगागुषद्भ्यो मुष्णतां पतये नमो नमो जीवद्भ्यो नक्तञ्चरद्भ्यो विक्रेन्तानां पतये नमः। नम उष्णीखिणे गिरिचराय कुलोञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो षड्भ्यश्च वो नमः। नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमः। नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो श्वपतिभ्यश्च वो नमो नम आव्याधिनी विविद्यान्तिभ्यश्च वो नमो नम उगणाभ्यस्त्रिगोहतिभ्यश्च वो नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रेभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमः। नमः शव्यः शवदिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रुतिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीढुष्टमाय च कुमते च नमो रसवाय च वामनाय च नमो बृहते च वरेकीयसे च नमो वृद्धाय च समृद्धे च नमोऽग्राय च प्रथमाय च नम आशवे च जिराय च नमः शीघ्राय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुद्ध्याय च। नमः सोऽव्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नम ऊर्वर्याय च खल्याय च नमो अन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नम आशुकेणाय चाशुरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृशाय च नमो निखङ्गिणे चेहुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः सायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कूल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वर्याय च नमो वीर्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्भवे च पशुपतये च नम उग्राय च भीमाय च नमोऽग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शक्याय च फेन्याय च नमः सिकत्याय च प्रभाज्याय च नमः किगौशिलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नम इरिण्याय च प्रपथ्याय च नमो वृद्ध्याय च गोष्ठ्याय च नमस्तल्भ्याय च गेह्याय च नमो हृदयाय च निवेप्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णशताय च नम उद्गुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नम इगुकृद्भ्यो दस्यश्च वो नमो नमो वः किरीकेभ्यो देवानां गुणधयेभ्यो नमो विचिन्वकेभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानां मेघां पशूनां माभेर्मारोन्मोचनः किञ्चनाममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यथा शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनूः शिवा विश्वाहा भेखजी शिवा ऋतस्य भेखजी तया नो मृढजीवसे परिनो रुद्रस्य हेतिर्वृणक्तु परिपेखस्य दुर्मतिरगायोः श्रीरामगौर्यस्तनुपमीडवस्तोकायतनयाय मृड मेढुष्टम शिवतम शिवो नः सुमना भव। परमे वृक्ष आयुधान्निधाय कृतिम् वसान आचर पिनाकम् विभ्रदागहि। विकिरिद्रविलोहित नमस्ते अस्तु भगवः। शास्ते सहस्रगोहेतयोऽन्यस्मान्निवपन्तु ताः। सहस्राणि सहस्रशो बाह्वोस्तव हेतयः। तासामीशानो भगवः पराचीनामुखाकृति। असङ्ख्याता सहस्राणि ये रुद्रा अधिभूम्याम्। एकाग्गुसहस्रयोजने वदन्वानि तन्मसि। अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि। एकाग्गुसहस्रयोजने वदन्वानि तन्मसि। नीलग्रीवाः शितिकण्ठा दिवग्गुं रुद्रा उपश्रिताः। एकाग्गुसहस्रयोजने वदन्वानि तन्मसि। नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः। एकाग्गुसहस्रयोजने वदन्वानि तन्मसि। जेव्रेक्षे खुशक्पिञ्जरा नीलग्रीवा विलोहिताः। एकाग्गुसहस्रयोजने वदन्वानि तन्मसि। जे भूतानामधिपतयो विशिखासः कपर्दिनः। एकाग्गुसहस्रयोजने वदन्वानि तन्मसि। जे पथम् पथि रक्षय ऐलभ्रेदा आयुर्युतः। एकाग्गुसहस्रयोजने वदन्वानि तन्मसि। जे तीर्थानि प्रचरन्ति श्रेकाहस्तानि खङ्गिणः। एकाग्गुसहस्रयोजने वदन्वानि तन्मसि। चेन्नेखु विविद्यन्ति पात्रेषु पिबतो जनान्न। एकाग्गुसहस्रयोजने वदन्वानि तन्मसि। ज एतावन्तश्च भूयागुसश्च दिशो रुद्रावितस्थिरे। एकाग्गुसहस्रयोजने वदन्वानि तन्मसि। नमोऽस्तु रुद्रेभ्यो ये दिवि येखं वरेखमिखवः। येभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः। तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते। जन्निक्मोजश्च नो द्वेष्टितमेखाञ्जम्भेर्मः। नमोऽस्तु रुद्रेभ्यो जेन्तर्क्षे जेखां वात इखवः। येभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः। तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते। जन्निक्मोजश्च नो द्वेष्टितमेखाञ्जम्भेर्मः। नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखां मन्नमिखवः। येभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः। तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते। जन्निक्मोजश्च नो द्वेष्टितमेखाञ्जम्भेर्मः। ॐ भूः ॐ भुवः ॐ स्वः ॐ तत्सत्।